महालक्ष्म्याः प्रवक्ष्यामि कवचं सर्वकामदं सर्वपापप्रशमनं सर्वव्याधिनिवारणं दुष्टमृत्युप्रशमनं दुष्टदारिद्र्यनाशनं ग्रहपीडाप्रशमनम् अरिष्टप्रविभञ्जनं पुत्रपौत्राधिजनकं विवाहप्रदम् इष्टदं चोरारिहारि जगताम् अखिलेप्सित कल्पकं सावधानमना भूत्वा शृणुत्वं शुकसत्तमा अनेकजन्म संसिद्धि लभ्यो मुक्तिफलप्रदं धनधान्यमहाराज्य सर्वसौभाग्यदायकं सकृत्पठनमात्रेण महालक्ष्मीः प्रसीदति क्षीराब्धिमध्ये पद्मानां कानने मणिमण्डपे रत्नसिंहासने दिव्ये तन्मध्ये मणिपङ्कजे तन्मध्ये सुस्थितां देवीं मरीचि जनसेवितां सुस्नातां पुष्पसुरभिं कुटिलालक बन्धनां पूर्णेन्दु बिम्बवदनाम् अर्धचन्द्रललाटिका इन्दीवरेक्षणां कामां सर्वाण्ड भुवनेश्वरीं तिलप्रसव सुस्निग्ध नासिकालङ्कृतां श्रियं कुन्दावदात प्रदना बन्धुकाधर पल्लवा दर्पणाकार विमलां कपोलद्वितयोज्ज्वलां माङ्गल्याभरणोपेतां कर्णद्वितय सुन्दरां कमलेश सुभद्राढ्ये अभयं दधति परं रोमराजि लता चारु मग्ननाभि तलोदरी पट्टवस्त्रसमुद्भासीं सुनितं वादिलक्षणां काञ्चनस्तम्भविभ्राजत् वारजानूरुशोभितां स्मर काहलिका गर्वहारि जङ्घा हरिप्रियां कमठी पृष्ठसदृश पादाब्जां चन्द्रवर्णकां पङ्कजोदरलावण्यां सुदलाङ्घ्रि दलाश्रयां सर्वाभरणसंयुक्तां सर्वलक्षणलक्षितां पितामहमहाप्रीतां नित्यतृप्तां हरिप्रियां नित्यकारुण्यललितां कस्तूरी लेपिताङ्किकां सर्वमन्त्रमयीं लक्ष्मीं श्रुतिशास्त्रस्वरूपिणीं परब्रह्ममयीं देवीं पद्मनाभकुटुम्बिनीं एवं ध्यात्वा महालक्ष्मीं यः पठेत् कवचं परम् महालक्ष्मीः शिरः पातु ललाटे मम पङ्कजा कर्णद्वन्द्वं रमा पातु नयने नलिनालया नासिकाम् अवदात् अम्बा वाचं वाग्रूपिणी मम दन्तान् अवतु जिह्वां श्रीः
अधरोष्टं हरिप्रिया चिबुकं पातु वरदा कण्ठं गन्धर्वसेविता वक्षः कुक्षीकरौ पायुं पृष्ठम् अव्यात् रमा स्वयम् कठ्योरुद्वयकं जानु जङ्घे पादद्वयम् शिवा सर्वाङ्गम् इन्द्रियं प्राणान् पायात् आयास हारिणी सप्तधातुं स्वयं जाता रक्तं शुक्लं मनोस्ति च ज्ञानं बुद्धिर्मनोत्साहान् सर्वं मे पातु पद्मजा मया कृतं तु यत्तद्वै तत्सर्वं पातु मङ्गला ममायुरङ्गकान् लक्ष्मीः भार्यां पुत्रांश्च पुत्रिकाः मित्राणि पातु सततम् अखिलं मे वरप्रदा ममारीनाशनार्थाय माया मृत्युञ्जया बलं सर्वाभीष्टं तु मे दद्यात् पातु मां कमलालया सहजं सोदरं चैव शत्रुसंहारिणी वधूः बन्धुवर्गं पराशक्तिः पातु मां सर्वमङ्गला यइदं कवचं दिव्यं रमायाः प्रयतः पठेत् सर्वसिद्धिम् अवाप्नोति सर्वरक्षां च शाश्वतीं दीर्घायुष्मान् भवेन्नित्यं सर्वसौभाग्यशोभितं सर्वज्ञः सर्वदर्शी च सुखितश्च सुखोज्ज्वलः सुपुत्रो गोपतिः श्रीमान् भविष्यति न संशयः तद्गृहेण भवेत् ब्रह्मन् दारिद्र्य दुरिताधिकम् नाग्निना दह्यते गेहो न चोराद्यश्च पीड्यते भूतप्रेत पिशाचाद्याः त्रस्ता धावन्ति दूरतः लिखित्वा स्थापितं यन्त्रं तत्र वृद्धिर्भवेत् ध्रुवम् नापमृत्युम् अवाप्नोति देहान्ते मुक्तिमान् भवेत् सायं प्रातः पठेद्यस्तु महाधनपतिर्भवेत् आयुष्यं पौष्टिकं मेध्यं पापं दुःस्वप्ननाशनं प्रज्ञाकरं पवित्रं च दुर्भिक्षाग्निविनाशनं चित्तप्रसादजनकं महामृत्यु प्रशान्तिदम् महारोगज्वरहरं ब्रह्महत्यादि शोधकं महासुखप्रदं चैव पठितव्यं सुखार्थिभिः धनार्थी धनमाप्नोति विवाहार्थी लभेत् वधूः विद्यार्थी लभते विद्यां पुत्रार्थी गुणवत्सुतान् राज्यार्थी लभते राज्यं सत्यमुक्तं भयाशुक महालक्ष्म्याः मन्त्रसिद्धिः जपात् सद्यः प्रजायते एवं देव्याः प्रसादेन शुकः कवचमाप्तवान् कवचानुग्रहेणैव सर्वान् कामान् अवाप्नुयात् सर्वलक्षणसम्पन्ना लक्ष्मीं सर्वेश्वरेश्वरीं प्रपद्ये शरणं देवी पद्मपत्राक्षवल्लभा